श्रीशुक उवाच अथ सिन्धुसौवीरपतेरहूगणस्य व्रजत इक्षुमत्यास्तटे तत्कुलपतिना शिबिकावाह पुरुषान्वेषणसमये दैवेनोपसादितः सद्विजवर उपलब्ध एष पीवायुवा संहननाङ्गो गोखरबद्धुरं वोढुमलमिति पूर्वविष्टिगृहीतैः सह गृहीतप्रसभमतदर्ह उवाह शिबिकां स महानुभावः यदा हि द्विजवरस्येषु मात्रावलोकानुगतेर्न समाहिता पुरुषगतिस्तदा विषमगतां स्वशिबिकां रहुगण उपधार्य पुरुषानधिवहत आह हे वोढारः साध्वतिक्रमत किमिति विषममुह्यते यानमिति अथ त ईश्वरवचः सोपालम्भमुपाकर्ण्योपायतुरीयाच्छङ्कितमनसस्तं विज्ञापयां बभूवुः न वयन्नरदेव प्रमत्ता भवन्नियमानुपथाः साध्वेव वहामः अयमधुनैव नियुक्तोऽपि न द्रुतं व्रजति नानेन सह वोढुमुह वयं पारयाम इति सांसर्गिको दोष एव नूनमेकस्यापि सर्वेषां सांसर्गिकाणां भवितुमर्हतीति निश्चित्य निशम्य कृपणवचो राजा रहुगण उपासितवृद्धोऽपि निसर्गेण बलात्कृत ईषदुत्थितमन्युरविस्पष्टब्रह्मतेजसं जातवेदसमिव रजसावृतमतिराः अहो कष्टं भ्रातर्व्यक्तमुरुपरिश्रान्तो दीर्घमध्वानमेक एव ऊहिवान् सुचिरं नातिपीवान संहननाङ्गो जरसा चोपद्रुतो भवान् सखेनो एवापर एते सङ्घट्टिन इति बहुभिप्रलब्धोऽप्यविद्यया रचितद्रव्यगुणकर्माशयः स्वचरमकलेवरे वस्तुनि संस्थानविशेषे अहं ममेत्यनध्यारोपितमिथ्या प्रत्ययो ब्रह्मभूतस्तूष्णीं शिबिकां पूर्ववद्वाः अथ पुनः स्वशिबिकायां विषमगतायां प्रकुपित उवाच रहुगणः किमिदमरे त्वं जीवन्मृतो मां कदर्थीकृत्य भर्तृशासनमतिचरसि प्रमत्तस्य च ते करोमि चिकित्सां दण्डपाणिरिव जनताया यथा प्रकृतिं स्वां भजिष्यस इति एवं बह्वबद्धमपि भाषमाणं नरदेवाभिमानं रजसा तमसानुविद्धेन मदेन तिरस्कृताशेष भगवत्प्रियनिकेतं पण्डितमानिनं स भगवान् ब्राह्मणो ब्रह्मभूतः सर्वभूतसुहृदात्मा योगेश्वरचर्यायान्नातिव्युत्पन्नमतिं स्मयमान इव विगतस्मय इदमाह ब्राह्मण उवाच त्वयोदितं व्यक्तमविप्रलब्धं भर्तुः समे स्याद्यदि वीरभारः गन्तुर्यदि स्यादधिगम्य मध्वापीवेति राशौ न विदां प्रवादः स्थौल्यं कार्श्यं व्याधय आधयश्चक्षुत्रिड्भयं कलिरिच्छा जरा च निद्रारतिर्मन्युरहं मदः शुचो देहेन जातस्य हिमेन सन्ति जीवन्मृतत्वं नियमेन राजन् आद्यन्तवद्यद्विकृतस्य दृष्टम् स्वस्वाम्यभावो ध्रुव ईड्य यत्र तर्ह्युच्यते सो विधिकृत्य योगः विशेषबुद्धेर्विवरं मनाक्च पश्यामयन्न व्यवहारतोऽन्यत् क ईश्वरस्तत्र किमीशितव्यं तथापि राजन् करवाम किन्ते उन्मत्तमत्तजडवत्स्वसंस्थाङ्गतस्य मे वीरचिकित्सितेन
अर्थः कियान् भवता शिक्षितेन स्तब्धप्रमत्तस्य च पिष्टपेशः। श्रीशुक उवाच एतावदनुवादपरिभाषया प्रत्युदीर्य मुनिवर उपशमशील उपरतानात्म्यनिमित्त उपभोगेन कर्मारब्धं व्यपनयन् राजयानमपि तथोवाह। स चापि पाण्डवेयसिन्धुसौवीरपतिस्तत्त्वजिज्ञासायां सम्यक् श्रद्धयाधिकृताधिकारस्तद्धृदयग्रन्थिमोचनं द्विजवच आश्रुत्य बहुयोगग्रन्थसम्मतं त्वरयावरुह्य शिरसा पादमूलमुपसृतः क्षमापयन् विगतनृपदेवस्मज उवाच कस्त्वन्निगूढश्चरसि द्विजानां बिभर्षि सूत्रं कथमोऽवधूतः कस्यासि कुत्रत्यैहापि कस्मात् क्षेमाय नश्चेदसि नोत शुक्लः। नाहं विशङ्के सुरराजवज्रान्न त्यक्षशूलान्न यमस्य दण्डात् नाग्न्यर्कसोमानिलवित्तपास्त्राच्छङ्के भृशं ब्रह्मकुलावमानात्। तद्ब्रूह्य सङ्गो जडवन्निगूढविज्ञानवीर्यो विचरस्य पारः वचांसि योगग्रथितानि साधो ननः क्षमन्ते मनसापि भेत्तुम्। अहं च योगेश्वरमात्मतत्त्वविदां मुनीनां परमं गुरुं वै प्रष्टुं प्रवृत्तः किमिहारणं तत्साक्षाद्धरिं ज्ञानकलावतीर्णम्। स वै भवान् लोकनिरीक्षणार्थमव्यक्तलिङ्गो विचरत्यपि स्वित् योगेश्वराणां गतिमन्धबुद्धिः कथं विचक्षीत गृहानुबन्धः। दृष्टश्रमः कर्मत आत्मनो वै भर्तुर्गन्तुर्भवतश्चानुमन्ये यथा सतो दानयनाद्यभावात् समूल इष्टो व्यवहारमार्गः। स्थाल्यग्नितापात् पयसोऽभितापस्तत्तापतस्तण्डुलगर्भरन्धिः देहेन्द्रियाश्वासयसन्निकर्षात् तत्संसृतिः पुरुषस्यानुरोधात्। शास्ताभिगोप्ता नृपतिः प्रजानां यः किङ्करो वै न पिनष्टिपिष्टम् स्वधर्ममाराधनमच्युतस्य यदीहमानो विजहात्यघौघम्। तन्मे भवान् नरदेवाभिमानमदेन तुच्छीकृतसत्तमस्य कृषीष्टमैत्रीदृशमार्तबन्धो यथातरे सदवध्यानमंहः। न विक्रिया विश्वसुहृत्सखस्य साम्येन वीताभिमतेस्तवापि महद्विमानात् स्वकृताद्धिमादृङ्नङ्क्ष्यत्यदूरादपि शूलपाणिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे दशमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।